पतये नमः ॐ विश्वरक्षाकृते नमः ॐ वाग्पते नमः ॐ ब्रह्मचारिणे नमः ॐ गजाननाय नमः ॐ ब्रह्मरूपिणे नमः ॐ कल्याणगुरवे नमः ॐ गणाध्यक्षाय नमः ॐ ब्रह्मविद्याय नमः ॐ विघ्नराज ॐ जिष्णवे नमः ॐ द्वैमातुराय नमः ॐ बलोथिदाय नमः ॐ द्विमुखाय नमः ॐ जितमन्मदाय नमः ॐ प्रमुखाय नमः ॐ ऐश्वर्यकारणाय नमः ओ नमः ॐ यक्षकिन्नरसेविताय नमः ॐ पूष्णे नमः ॐ सुखनिधये नमः ॐ गणाधीशाय नमः ॐ अग्रगण्याय नमः ॐ सुरारिज्ञाय नमः नमः ॐ अग्रगामिने नमः ॐ मान्याय नमः ॐ अभीष्टवरदाय नमः ॐ चामीकरप्रभाय नमः ॐ महाबलाय नमः महा। ॐ भक्तनिधये नमः ॐ सर्वोपान्याय नमः ॐ लम्बजटराय नमः ॐ मज्गजलप्रदाय नमः ॐ धृतिमते नमः ॐ शृङ्गारिणे नमः ॐ उन्मतवेषाय नमः ॐ मश्रितवत्सलाय नमः ॐ वटवे नमः ॐ वस्त्रकृते नमः ॐ गालाय नमः ॐ ज्योतिषे नमः ॐ सर्वस्मय नमः ॐ हेरम्भाय नमः ॐ भावगम्याय नमः ॐ सर्वकर्त्र्यमः ॐ ॐ ग्रीवाय नमः ॐ हर्स्वग्रीस्वाय नमः ॐ प्रभवे नमः ॐ मजगळस्वराय नमः ॐ मज्जलस्वराय नमः ॐ प्रमदाय नमः ॐ मणिकिण्कि किङ्किणी मेखलाय नमः ॐ मणिकिङ्किणी मेघलाय नमः ॐ प्रमोदोनेत्रे नमः ॐ विश्वनेत्रे नमः ॐ विराट्पते नमः ॐ विश्वकृशे नमः ॐ अव्युक्ताय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ मन्त्रिणे नमः ॐ सरसाम्बुनिधाय नमः ॐ कुमारगुरवे नमः ॐ प्रमदाय नमः ॐ दिव्याङ्गाय नमः ॐ कुज्ञारासुर नमः ॐ प्राज्ञाय नमः ॐ समस्तदेवामूर्त नयन्त्रे नमः ॐ सततोधिदाय नमः ॐ सततोधिदाय नमः ॐ विघातकारिणे नमः ॐ कपिद्ध पसनप्रियाय नमः ॐ कपिद्ध पसनप्रियाय नमः